ब्रह्मरूपमादिमध्यशेषसर्वभाषकम् भावशतकहीनरूपनित्यसत्तमध्ययम् वङ्मनौति गोचरं च नेति नेति भावितम् तन्नमामि देव देव राम कृष्णमीश्वरम् आदितेयभीहरं शुरारिदैत्यनाशकम् साधुशिष्टकामदं महीशुभारहारकम् सस्मरूपतत्तकं युगे युगे च दर्शितम् तन्नमामि देव देव राम कृष्णमीश्वरम् सर्वभूतसर्गकर्मसूत्रबन्धकारणम् येन कर्म पापपुण्यतारतम्य साधनम् बुद्धिवाशसाक्षिरूपसर्वकर्मभासनम् तन्नमामि देव देव राम कृष्णमीश्वरम् सर्वजीवपापनाशकारणं भवेश्वरम् शिक्षितं च गर्भवासदेहधानमीदृशम् यापितं सलीलया च येन दिव्यजीवनम् तन्नमामि देव देव राम कृष्णमीश्वरम् तुल्यलोष्वकाञ्चनं च हेयनेऽधिगतम् स्त्रीषु नित्यमातृभावशक्तिरूपभावकम् येन भक्तिभुक्तिमुक्तिशुद्धबुद्धिदायकम् तन्नमामि देव देव राम कृष्णमीश्वरम् सर्वधर्मकम्ममूलसत्ततत्तदेशकम् सिद्ध सर्वसंप्रदाय सम्प्रदायवर्जितम् सर्वशास्त्रमर्मदर्शि सर्वविन्निरक्षरम् तन्नमामि देव देव राम कृष्णमीश्वरम् चारुदर्शकालिका सुगीतचारुगायकम् कीर्तनेषु मत्तवच्चनित्यभावविह्वलम् शुभदेशदायकं हि शोकतापवारकम् तन्नमामि देव देव राम कृष्णमीश्वरम् पादपद्मतत्तबोधशान्तिसौख्यदायकम् सत्यचित्तभक्तसूनुनित्यवित्तवर्धकम् दम्भिदर्पदारुणन्तनिर्भयं जगद्गुरुम् तन्नमामि देव देव राम कृष्णमीश्वरम् पञ्चवर्षबालभावयुक्तहंसरूपिणम् सर्वलोकरञ्जनं भवाब्धिसङ्गभञ्जनम् शान्तिशोकसन्मजीवजन्मभीतिनाशनम् तन्नमामि देव देव राम कृष्णमीश्वरम् धर्महानहारकं तद्धर्मकर्मवारकम् लोकधर्मचारणं च सर्वधर्मकोविदम् त्यागि गेहि सर्वनित्यपावनं द्विपङ्कजम् तन्नमामि देव देव राम कृष्णमीश्वरम् तन्नमामि देव देव राम कृष्णमीश्वरम् तन्नमामि देव देव राम कृष्णमीश्वरम्। ॐ शापकाय च धर्मस्य सर्वधर्मं सरूपिणे अवतार वरिष्ठाय रामकृष्णाय ते।